ओम गुरुर्ब्रह्मा गुरुर्विष्णू गुरुर्देवो महेश्वरः गुरु साक्षात परब्रह्मा तस्मै श्री गुरवे नमः। अखंड मंडलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिः द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलचलं सर्वादिसाक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। असतो मा सद्गमया तमसो मा ज्योतिर्गमया मृत्योर्मा अमृतंगमया सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। पूर्णमद पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते पूर्णमेवावशिष्यते। ओम शांतिः शांतिः शांतिः। श्री कृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता पारायण प्रारंभः गीता प्रभावः। गीता शास्त्रमिदं पुण्यं यः पठेत् परयतः पुमान् विष्णोः पदमवाप्नोति भयशोकादिवर्जितः। गीताध्ययनशीलस्य प्राणायामपरस्य च नैव सन्ति पापानि पूर्वजन्म कृतानि च। मलनिर्मोचनं पुंसां जलस्नानं दिने दिने सकृद्गीताम्भसि स्नानं संसारमलमोचनम्। गीता सुगीता कर्तव्या किं नैकै शास्त्रविस्तारै या स्वयं पद्मनाभस्य मुखपद्माद्वि निस्मृता। भारतमृता सर्वस्वं विष्णोर्वक्ताद्वि निस्तृतं गीता गंगोदकं पीत्वा पुनर्जन्म न विद्यते। सर्वोपनिषदो गावो दुग्धा गोपालनन्दनः पार्थो वसुसुती भोक्ता दुग्धा गीतामृतं वहत। एकं शास्त्र देवकी पुत्र गीतम् एको देवो देवकी पुत्र एव एको मन्त्रसस्य नामानि यानि कर्तव्यापि का तस्य देवस्य सेवा। अथ श्रीमद्भगवद्गीता न्यासादिः। ओम अस्य श्रीमद्भगवद्गीता शास्त्र महामन्त्रस्य भगवान् वेदव्यास ऋषिः अनुष्टुप् छन्दः श्रीकृष्ण परमात्मा देवता। अशोच्यान नवशोच्यस्त्वां प्रज्ञावात्वाञ्च भाषसे इति बीजं सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज इति शक्तिः। अहं त्वां सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इति कीलकम्। अथ करन्यासः नैनं छिद्यन्ति शस्त्राणि नैनं दहन्ति पावकः इति अंगुष्ठाभ्यां नमः। न चैनं क्लेदयन्त्यापो न शोषयति मारुतः इति तर्जनीभ्यां नमः। अचेद्यो यमदा व्योममक्लेद्यो स शोष्य एव च इति मध्यमाभ्यो नमः। नित्यसर्वगतः स्थाणुरोचनलसं सनातनः इति अनामिकाभ्यां नमः। पश्य मे पार्थरूपाणि शतशोतसा सहस्रशः इति कनिष्ठकाभ्यां नमः। नानाविधानि दिव्यानि नानावर्णकृतानि च इति करतलकर पृष्ठाभ्यां नमः इति करन्यासः। अथ हृदयादिन्यासः नैनं छिद्यन्ति शस्त्राणि नैनं दहति पावकः इति हृदयाय नमः। न चैदं न क्लेदं क्लेदयन्त्यापो न शोषयति मारुतः इति शिरसे स्वाहा। अच्छेद्यो यमदा व्योमयम क्लेद्यो शोष्य एव च इति शिखायै वश्यष्ट। नित्यः सर्वगतः स्थाणुरचलोऽयं सनातन इति कवचाय हुं। पश्य मे पार्थरूपणे शतशोता सहस्रश इति नेत्रत्रयाय वौषट। नानाविधानि दिव्यानि नानावर्णकृतानि च इति अस्त्राय फट् नमः।
इति हृदयादिन्यासः श्रीकृष्णप्रीत्यर्थे भक्तिज्ञानवैराग्यसिद्ध्यार्थे पाठे विनियोगः। अत ध्यानम्। ॐ पार्थाय प्रतिबोधितां भगवतां नारायणेन स्वयं व्यासेन ग्रन्थितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्बा त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीम्। नमोऽस्तु ते व्यासविशालबुद्धे पुल्लारविन्दायत पत्रनेत्रे येन त्वया भारततैलपूर्णः प्रज्वलितो ज्ञानमयः प्रदीपः। प्रपन्नपारिजाताय तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतहुते नमः। सर्वोपनिषदो गावो दुग्धा गोपालनन्दनः पार्थो वत्स सुधीर्भोक्ता दुग्धा गीतामृतं महता। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। भीष्मद्रोण तटा जयद्रथा जला गान्धार नीलोत्पला शल्यग्राहावती कृपेण वहनी कर्णेन वेलाकुला। अश्वत्थाम विकर्ण घोर मकरा दुर्योधनावर्तिनी स्तोतीर्णा खलु पाण्डवैरण नदी कैवर्तकः केशवः। पराशरार्वचः सरोजममलं गीतार्थगङ्गोत्कटं नानाख्यानककेसरं हरिकथा सम्बोधना बोधिताम्। लोके सज्जन षट्वदैरहरः पेशीयमानं मुदा भूयाद्भारपपङ्कजं कलिमलप्रतंसी न श्रेयसी। मूकं करोति वाचालं पङ्गुलङ्घयते गिरिं यत्कृपां तमः वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यै स्तवै वेद्यै साङ्गपद क्रमोपनिषदै गार्यन्ति यं सामगः। ध्यानावस्थितद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं तं विदुः सुरासुरगणदेवाय तस्मै नमः।